श्रीगुरुभ्यो नमः हरिः ओम् ॐ नमो भगवते वासुदेवाय श्रीकृष्णाय परब्रह्मणे नमः अथ श्रीमन्नारायणीयम् अष्टमम् दशकं प्रलयवर्णनम् जगत्सृष्टिप्रकारवर्णनम् च प्राकृत प्रक्षयान्ते ब्राह्मे कल्पे ह्यादि मे लब्ध जन्म ब्रह्म भूयस्त्वत्त एवाप्य वेदान् सृष्टि पूर्व कल्पोपमानां सोयं चतुर्युगसहस्रमितान्यहानि तावन्मिताश्चरजनीर्बहुशो निनाय निद्रात्यसौ त्वयि निलीय समम् स्वसृष्ट्यैः नैमित्तिकप्रलयमाहुरतोऽस्य रात्रिम् अस्मादृशाम् पुनरहर्मुखकृत्यतुल्याम् सृष्टिम् करोत्यनुदिनम् स भवत्प्रसादात्

दिनावसानेऽथ सरोजयोनिः सुषुप्तिकामास्त्वयि सन्निलिल्ये जगन्ति चत्वज्झठरं समीयुः तदेतमेकार्णवमासविश्वं तवै वेशे फणिराजिशेषे जलैकशेषे भुवने स्म आनन्दसान्द्रानुभवस्वरूपः स्वयोगनिद्रा परिमुद्रितात्मा कालाख्यशक्तिम् प्रलयावसाने प्रबोधयेत्यादिशता किलादौ त्वया प्रसुप्तम् परिसुप्तशक्तिव्रजेन तत्राखिल चतुर्युगाणाञ्च सहस्रमेवम् त्वयि प्रसुप्ते पुनरद्वितीये शक्ति प्रथम प्रबुद्ध किल विश्वनाथ विबु्य चत्वं जलगर्भशायिन विलोक्य लोकान अखिला प्रलीना सूक्ष्मतया निजा तस्थिषु विश्वेषु ददाथ दृष्टि तस्तस्तदीया दयिना भीरंणाः उदनचितं किंचन दिव्यपद्मं नीलिन निशेश पदार्थमाला संक्षेपरूपं मुकुलायमानं तदेतदं होरुहकुड्मलंते कलेबरातो यपथे प्ररुध्धम् बहिर्निरीतम् परितस्पुरबधिः वधाम भीरद्वान् पत्रे नितरा विचि तस्वीरधृते सरोजे सपद्मजन्मा पद्मजन्मा विधिरा विरासीयं प्रबुद्धाखिल वेदराशि अस्मिन् परात्मान्ननुपाद्मकल्पे त्वमित्थमुत्थापितपद्मयोनिः अनन्तभूमा मम रोगराशिम् निरुन्धि वातालय इति श्रीमन्नारायणीये प्रलयवर्णनम् अष्टमं दशकं समाप्तं नारायणाखिलगुरो नारायणाखिलगुरोमस्ते नारायणखिलगुरो भगवन्नमस्ते अथ श्रीमन्नारायणीयं नवमं दशकं जगत्सृष्टिवर्णनम् स्थितः स कमलोद्भवस्तव हि नाभिपङ्केरुहे उदितमित्यनालोकयन् तदीक्षणकुतूहलात् चतुर्वदनतामगाद्विकसदष्टदृष्ट्यम्बुजाम् महार्णवविघूर्णितम् कमलमेव तत्केवलं केवलम् विलोक्य तदुपाश्रयन् तव तनुन्तु नालोकयन् कयेश कमलोदरे महति निःसहा ह्ययम् समजनीति चिन्तामगात् अमुष्य हि सरोरुहः किमपि सम्भवेत् इति स्म कृतनिश्चयः सखलुत् नालरन्ध्राध्वना स्वयोगबलविद्यया समवरूढवान् प्रौढधीः त्वदीयमतिमोहनन्न तु दृष्टवान् ततः सकलनालिका मार्गयन् प्रयस्य शतवत्सरम् किमपि नैव सन्दृष्टवान् निवृत्यकमलोदरे सुखनिषण्णैकाग्रधीः समाधिबलमादधे भवदनुग्रहैकाग्रही शतेन परिवत्सरैर्दृढः समाधिबन्धो लसत् प्रबोदविशदीकृतः स खलु पद्मिनीसम्भवः अदृष्टचरमद्भुतन्तवहि रूपमन्तर्दृशा व्यचष्ट किरीटमकुटोल्लसत्कटकहारकेयूरयुम् मणिस्फुरितमेखलम् सुपरिवीतपीताम्बरम् कलाय कुसुमप्रभङ्गलतलोल्लसत् वपुस्तदयि भावये हरे जय जय प्रभो पद मुपैषि दृष्ट्या दृशो कुरुष्व धियमाशु मे भुवन निर्मित कर्मठा इति द्रुहिण वर्णित स्वगुण भंहिमा पाहिमा लभस्व भुवन त्रयी रचन दक्षता मक्षता गृहाण मदनुग्रहं कुरु तपश्च भूयो विदे <clears throat> भवद्वखिलसाधनीमैच च भक्तिरत्युत्कटे च्युदीर्यमगिरमादधामुदितचेतसौवेधसं शतं कृततपास्ततः स खलु दिव्यसंवत्सरान् अवाप्य च तपो बलं मतिबलं च पूर्वाधिकम् उदीक्ष्य किल पङ्कजौ वायुना भवद्बलविजृम्भितः पवनपाथसि पीतवान् तवैव कृपया पुनः सरसि जेन तेनैव सः प्रकल्प्य भुवनत्रयीम् प्रववृते प्रजा निर्मितौ तथाविधकृपा भरो गुरुमरुत्पुराधीश्वर त्वमाशु परिपाहि माम् गुरुदयोक्षितैरीक्षितैः इति श्रीमन्नारायणीये जगत्सृष्टिवर्णनम् नाम नवमम् दशकम् समाप्तम् नारायणखिलगुरो भगवन्नमस्ते नारायण अखिलगुरो भगवन्नमस्ते अथ श्रीमन्नारायणीयम् दशमम् दशकम् सृष्टिवैविध्यवर्णनम् वैकुंठ वर्धित बलोथ भवत् प्रसादात् अम्भोजयो निरसृजत् किल जीव देहान् स्तास्नूनि भूरु हमयानि तथा तिरश्चाम् जाति मनुष्य निवहान पि देव वेदान् मिथ्याग्रम मिथ्याग्रहास्मि मतिराग विकोप भीतिः अज्ञान मिति पञ्चविदां स्वसृष्ट्वा उद्दामतामस पदार्थविधानधूनः तेने त्वदीयचरणम् स्मरणम् विशुद्ध्यै तावः ससर्ज मनसा सनकम् सनन्दम् भूयः ते सृष्टिकर्मणि तु तेन नियुज्यमानाः त्वत्पादभक्तिरसिका तावत् प्रकोपमुदितं प्रतिरुन्धतोऽस्य भ्रूमध्यतो जनिमृढो भवदेकदेशः नामानि मे कुरुपदानि च हा विरिञ्चे त्यादौ रुरोद किल तेन स रुद्रनामा एकादशा वय तयाच विभिन्न रूपम रुद्र विधाये दयिता वनिताश्च तत्वा तावन्त्य दत्त च पदानि ब्रवत् प्रनुन्ह प्राह प्रजा विरचनाय च सादरंतम रुद्राभि सृष्ट भयदाकृति रुद्र संघ संपूर्यमान भुवन त्रयभीत चेताः मामा प्रजा सृज तपश्चरमंगलाये त्याचष्टकंकमलभूर्भवदीरीतात्मा तस्यात सर्गरसिकस्य मरीचर मरी चिरत्रिहि तत्रांगिरा क्रुक्रतुमुनि पुलह पुलस्य जायत ब्रुगुश्च वशिष्ठ दक्षौ श्री नारदश्च धर्मादिकान धर्मादिकानभिसृजन्न थ कर्तमञ्च वाणी विधाय विधिरंगज संकलो भूत संकुलो भूत त्वद्बूदितैः उद्बोधितश्च विरराम तमो विमुञ्चन् वेदान् पुराण निवहानपि सर्वविद्याः कुर्वन्निजानन गणाश्चतुराननोसौ पुत्रेषु तेषु विनिधाय स सर्गवृद्धिम् अप्राप्नुवंस्तव पदाम्बुजमाश्रितो भूत् जानन्नुपायमथ देहमजो विभज्य त्रिपुंस भावम भजन्म नुतद्वधूभ्याम् ताभ्यां च मानुषकुलानि विवर्धयं गोविंद मारुत पुरेशनिरुन्धिरोगान् इति श्रीमन्नारायणीये सृष्टिवैविध्यवर्णनन्नाम दशमं दशकं समाप्तम् नारायणाखिलगुरो भगवन् नमस्ते नारायणाखिलगुरो भगवन् नमस्ते अथ श्रीमन्नारायणीयम् एकादशम् दशकम् सनकादीनां वैकुण्ठप्रवेशवर्णनम् जयविजयशापवर्णनम् हिरण्यकशिपु च क्रमेण सर्गे परिवर्धमाने कदापि दिव्या सनकादयस्ते भवद्विलोकाय विकुण्ठलोकम् प्रपेदिरेमारुतमन्दिरेश मनोज्ञनेश्रेयसनकादनाद्यैः अनेकवापी मणिमन्दिरैश्च अनोपमन्तम् अनोपमं तम् मुनीश्वरा निकेतम् मुनिश्वराव प्रापुरतीतक अक्षयः भवत् विद्रुक्षुन भवनम् विविक्षुन द्वास्थाव सर्वम् भवत्प्रेरणयैव भूमन् वैकुण्ठलोकानुचितप्रचेष्टौ कष्टौ युवान् दैत्यगतिम् भजेतम् इति प्रशप्तौ भवदाश्रयौ तौ हरिस्मृतिर्नोऽस्वितिनेमतुस्तान् <coughs> तदेददज्ञाय भवानवाप्तः सहैव लक्ष्म्या बहिरम्बुजाक्ष कगेश्वरां सार्पितचारुबाहुः आनन्दयस्त्वानभिराममूर्त्या प्रसाद्य गिर्भिस्तु वतो मुनीन्द्रान् अनन्यनाथावथ पार्श्वदौतौ संरम्भयोगेन भवस्त्रिभिर्माम् उपेतमित्यात्त कृपन्यगादिः ृत्या वथ काश्यपात्तौ सुरारिवीरा उदितौ दितौ द्वौ सन्ध्यासमुत् ष्टचेष्टौ यमौ च लोकस्य यमाविवान्यौ हिरण्यपूर्वः कशिपुः किलैकः परो हिरण्याक्ष इति प्रतीतः उभौ भवन्नाथमशेषलोकं वृषान्यरुन्धा निजवासनान्धौ तयो हिरण्याक्षमहासुरेन्द्रः प्रणाय धावन्ननवाप्तवैरी भवत्प्रियाङ्क्षां सलिले निमज्य चचार गर्वाद् गदावान् ततो जलेशा सदृशं भवन्तं निशम्य स्वां भक्तैकदृश्यस्य कृपानिधे त्वम् निरुन्धिरोगान्मरुदालयेश इति श्रीमन्नारायणीये सनकादीना वैकुण्ठप्रवेशवर्णनम् जय विजयशापवर्णनम् हिरण्यकशिपु हिरण्यो एका दशकं एकादशम् दशकम् समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ श्रीमन्नारायणीयम् द्वादशं दशकं वराहावतारवर्णनम् भूम्युक्तरवर्णनञ्च स्वायंभुवो मनुरथो जनसर्गशील दृष्ट्वा महीम समये सलिले निमग्ना त्रष्टारमापशरण भवदंघ्रि सेवा तुष्टाशय मुनिजन सह सत्यलोके कष्ट प्रजा सृजति मय्यव निर्निमग्ना स्थानं सरोज प्रजानां इत्येवमेष कथितो मनुना स्वयम्भोः अम्भोरुहाक्षतवपादयुगम् व्यचिन्तीत् आहा विभो जलमहन्यपिबं पुरस्तात् अद्यापि मज्जति मही किमहङ्करोमि इत्थन्त्वदङ्घ्रियुगलम् शरणै यतोऽस्य नासा पुटाः समभवः कोल रूपी अंगुष्ठ मात्र वपुर पतित पुरस्ता भूयोथ कुंभि सदृश समजृंभतास्त्वम् अभ्रे तथा विधमुदीक्ष्य भवन्त मुच्यैः विस्मेरताव विदिगर वि, विदिरगा सहसूनुभिस्वैः कोसावचिन्त्यमहिमा किटिरुत्थितो मे नासा पुटात् किमु भवेदजितस्य माया इत्थौ विचिन्तयति धातरि शैलमात्रः सद्यो भवन् किल गोर्हघोरम् कन्ते सत्यस्थिता मुनोर्नुर्भव तत्स्रोत्रहर्षुमना पिणद भूय तोयाशय विपुलमूर्तिरवातरस्व ऊर्ध प्रसारी पिधू धूत रोम प्रोक्षिप्त बालधिर्वान्मुख घोर स्तोतृन्मुनि शिशिरयन्नवतेरितत्वम् अन्तर्जलन्तदनुसङ्कुलनक्रचक्रम् भ्राम्यन्तिमिङ्गिलकुलम् कलशोर्मिमालम् आविष्यभीषणरवेण रसातलस्थान् आकम्पयन् वसुमतीमगवेषयस्त्वम् दृष्ट्वा थैत्यहतकेन रसातलान्ते संवेशिता कूट आपातुकान कूटकिटीर्विभो ुन विगणय्युरिखेटा ंष्टाङ्कुरेण वसुधा मदधा सलीलम् अभ्युद्धरन्नरान् दशनाग्रलग्नम् मुस्ताङ्कुराङ्कितैव धिकपिवरात्मा उद्धोतघोरसलिलाजलधेरुदञ्चन् क्रीडावराहवपुरीश्वर किति इति श्रीमन्नारायणीये चेति द्वादशम् दशकम् समाप्तम् नारायणाखिलगुरो भगवन् नमस्ते नारायणाखिलगुरो भगवन् नमस्ते अथ श्रीमन्नारायणीयम् त्रयोदशं दशकं हिरण्याक्षवधवर्णनम् हिरण्याक्षन्तावद्वरद चरन्तं साम् वर्ते पयसि निजजङ्घा परिमिते भवद्भक्तो गत्वा कपटपटुधिर्नारदमुनिः शनैरूचे नन्दन् दनुजमतिनिन्दस्तव बलम् हरति भवदीयां वसुमती प्रभो कष्टं कष्टं किमिदमिति तेनाभिगदितः नदन् क्वासौ क्वासा विति समुनिना दर्शितपतः भवन्तं सम्प्रापद्धरणिधरमुद्यन्तमुदकात् अहो हारण्योऽयं मृगहिति हसन्तं बहुतरैः दुरुक् तैर् विद्यंतं दितिसुतमवज्ञाय भगवन् महीम दृष्ट्वा दमश्रा शिरसि च कितां स्वे नमहसा पयोधा वाधाय प्रसभमुदयन्थामृधविधौ गदापाणौ दैत्ये त्वमपि गृहीतोन्नत गदह नियुद्धेन क्रीडन घटघटरौ गता उद्गुष्ठ वियता णालोकौत्सुक्यात् मिलति सुरसङ्घे द्रुतममुं निरुन्ध्या सन्ध्यातस् प्रथममिति दात्रा जगदिशे गदोन्मर्दे तस्मिन् तव खलु गदा यान्दति भुवः गदाघाताद् भौमौ झटिति पतितायामहः भोः मृदु यत् दनुजकुलनिर्मूलनचणं महाचक्रं स्मृत्वा करभुवि दधानोरुचिषे ततः शूलङ्कालप्रतिमऋषि दैत्ये विसृजति त्वयिच्छिन्दत्येन करकलितचक्रप्रहरणात् समारुष्टो मुष्ट्या स खलु विदुदं समतनोत् त्वयि किल जगन्मोहन करीहि भवचक्र ज्योतिष कणलवनिपाते न विधुते ततो माया चक्रे वितत घन मनसं गरिष्ठा भीर मुष्टि प्रवृत्ति भीर विघ्नंत मसुरं स्वपान स्वपादांगुष्टेना श्रवण पदमूले निरवधीहि

स्वपि कुशलगणश्चक्षुषि घृतः घृतं चतुर्होता रोङ्घ्रौ सृगपि वदने चोदरयिडा ग्रहाजिह्वा जिह्वायान्ते परपुरुषकर्णे च चा चमसा विभो सोमो वीर्यं परदगलदेशेऽप्युप्युपसदः मुनीन्द्रैरित्यादिस्तवनमुखरैर्मोदितमना महीयस्या मूर्त्या विमलतरकीर्त्या च विलसन् स्वदिष्ण्यम् सम्प्राप्तः सुखरसविहारी मधुरिपः निरुन्ध्या मे सकलमपि वातालयपते इति श्रीमन्नारायणीये हिरण्याक्षवधवर्णनन्नामा त्रयोदशम् दशकम् समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन् नमस्ते अथ श्रीमन्नारायणीयम् चतुर्दशम् दशकम् कपिलोपाख्यानम समन स्मृत तावकांघ्रियुग्म समनु पंकज संभवांग जन्म निज मंतर मंतराय मंतरा हीनम चरितंते तत्र कर्दमाख्यः दृहिणच्छायभवस्तदीयवाच दृथसर्गरतो निसर्गरम्यम् भगवन् स्वामयुतम् समाश् समासषेवे गरुडोपरिकालमेघककम्रम् विलसत्केलिसरोजपाणिपद्मम् असितोल्लसिताननविभो त्वम् वपुरा विष्कुरुषेश्मकर्दमाय स्तुवते पुलकावृताय तस्मै मनुपुत्रिन्दयितान्न वापि पुत्रीः कपिलम् च सुतम् स्वमेव पश्च पश्चात् स्वगतिम् चाप्यनुगुगृह्य निर्गतो भूः समनुश्यतरूपया महिष्या गुणवत्या सुतया च देवहूत्या भवदीरितनारदोपदिष्टः समगात्कर्दममागति प्रतीक्षम् मनुनोपहृताञ्च देवहूतिम् तरुणीरत्नमवाप्यकर्दमोऽसौ भवदर्चननिवृतोऽपि तस्याम् दृढशुश्रूषणया दधौ प्रसादम् स पुनः दयिता कामकृते कृते विमाने वनिताकुल सङ्कुलो संकुल, नवात्मा व्यहरद्देवपथेषु देवहूत्या शतवर्षमतव्यतीत्य सोऽयम् नवकन्याः समवाप्य धन्यरूपाः वनयाम समुद्यतोऽपि कान्ता हितकृत्वज्जनोत्सुकोऽन्यवात्सीत् निजभर्तु गिरा भवन्निषेवा निरतायामथ देवदेवहूत्याम् जनानाम् प्रतयिष्यन् परमात्मतत्त्वविद्याम् वनमेयुषि प्रसन्ने मुपादिशञ्जनन्यै कपिलात्मकवायुमन्दिरे तत्त्वं परिपाहि माङ्गदा गदौघात् इति श्रीमन्नारायणीये कपिलोपाख्याननन्नामा चतुर्दशं दशकं समाप्तं नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ श्रीमन्नारायणीयम् पञ्चदशं दशकं कपिलोपदेशः मतिरिह गुणसत् गुणसक्ता बन्धकृत्तेष्वसत्ता त्वमृतकुदुपरुन्धे भक्तियोगस्तु सक्तिं महदनुगमलभ्या भक्तिरेवात्रसाध्या कपिलतनुरिति त्वं देवहुत्यैन्यगादीः प्रकृति महादहंकाराश्च मात्राश्च भूतानि पुरुषो पंचविंशह इति विदितविभागो मुच्यते सौ प्रकृत्या तनुऋतित्वं देवहुत्यज्ञगादीहि प्रकृति गता गुणों पुरुषो यम यदितु सजति तस्यां तद्गुणा संभजेरन मदनु भजत तत्त्वालो चनेसाप्यपे यात कपिलतानुरितित्वन देवहुत्यन्यगः अदी మతంగం గరుడ దివ్య సమధిఢం దివ్యభూషాయుం రుచితులమాలం శీలయేతానువేలం కపిలతనురివేవూత్యగా మమ గుణగణీలా కణనైర్కీర్తనాద్యై మయి సురసరిదోఘ ప్రత్యచినువృత్తి వృత్తిహి भवती परम साहिम मृत्योर विजय त्रि कपिला तनु ऋतित्वन देवहुत्क्येन्यगा आदि हि आहा बहु लहिम्सा संचेतार थाई कुटुंबम प्रतिदिनम मानो पोषनं विशति हि ग्रहसक्तो यातनाम माया भक्ता हा कपिला యువతిజరఖిన్నో జాతోధప్యకాండే ప్రసవగలితోః పీడయల్లంఘ్య బాల్యం పునరపి బత ముతారుణ్యకాళే కపిలతనురితివూత్యీ पितृसुरगण या धार्मिको यो गृहस्थः स काले दक्षिणाधोपगामी महिनिहितम कामं कर्म तु दक्पथार्थं इति सुविदित वेद्यां देवहे देवहूतिं कृतनुतिमनुगुह्यत्वं गतो योगी संघैः विमल मतिरथा सौ भक्ति योगे न मुक्ता तमी जनहिता वर्तसे प्रागुदीच्या परम कि भोज भक्ति सकल भय विनेत्री का सर्व कामोपनेत्री वदसि खलु दृढ़ धूय भू गुरुपवनपुरेशायुपाधस्त्वभक्तिम् इति श्रीमन्नारायणीये कप् कपिलोपदेशन्नामा पञ्चदशम् दशकम् समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते